अथ द्वादश्योतिर्लिङ्गानि श्रीगणेशाय नमः। ॐ सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम्, उज्जयिन्यां महाकालम्, ओंकारं ममलेश्वरम्, परल्यां वैद्यनाथं च डाकिन्यां भीमशंकरम्, सेतुबन्दे तु रामेशं नागेशं दारुकावने, वाराणस्यां तु विश्वेशं त्र्यंबकं गौतमीतटे, हिमालये तु केदारं गोसृणेशं शिवालये। एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठेन्नरः, सप्तजन्मकृतं पापं स्मरणेन विनश्यति, स्मरणेन विनश्यति, स्मरणेन विनश्यति। इति द्वादश ज्योतिर्लिङ्गानि। ॐ